नाणकात्मकं ऋणम्। कस्मिंश्चित् ग्रामे रामः नाम कश्चन निर्धनः आसीत्। तस्य समीपे किञ्चित् ऊर्णम् आसीत्। ग्रामे एव विक्रयणं करोमि चेत् अधिकं धनं न लभ्येत, किन्तु एतावत् अल्पम् ऊर्णं विपणिं नयामि चेत् सर्वे हसेयुः इति सः चिन्तितवान्। अतः सः एकस्मिन् स्यूते बहुविधानि पर्णानि पूरयित्वा ऊर्ध्वभागे ऊर्णं स्थापयित्वा विपणिं प्रति प्रस्थितवान्। एतादृशः एव सोमः नाम कश्चन युवकः अपि विपणिम् आगतवान्। तस्य स्यूते पादोनभागमितानि हरितकीफलानि, तेषाम् उपरि पूगीफलानि च आसन्। विपणे अन्तः गन्तुं रामस्य धैर्यं न आसीत्। प्रवेशप्रदेशात् अनतिदूरे एव एकः वृक्षः आसीत्। रामः तस्य अधः उपविष्टवान्। सोमः अपि तत्रैव आगत्य उपविष्टवान्। उभौ अपि परस्परं वार्तालापं कृतवन्तौ। रामः स्वस्यूतात् ऊर्णं दर्शयन् उत्तमम् ऊर्णम् इति उक्तवान्। सोमः अपि स्वस्यूतात् पूगफलं निष्कास्य प्रदर्शयन् पश्यतु, एकैकम् अपि निम्बुकम् इव अस्ति इति उक्तवान्। विपण्यां कोलाहले अस्मान् कोऽपि न परिगणयति, अतः आवां स्वस्य वस्तुनः विनिमयं करवाव चेत् कथम् इति पृष्टवान् सोमः। ऊर्णस्य कृते पूगफलस्य विनिमयः इति वदन् अपि रामः अन्तरङ्गे तु सन्तोषम् एव अनुभूतवान्। पूगफलं तावत् सुवर्णमूल्यकम्, तथापि एतत् अतिरिच्य एकं नाणकम् अपि दास्यामि इति उक्तवान् सोमः। तदा रामः विनिमयप्रस्तावम् अङ्गीकृतवान्। अनन्तरम् उभौ अपि स्यूतस्य विनिमयं कृतवन्तौ। आगच्छामि इत्युक्त्वा सोमः ततः प्रस्थितवान्। तदा रामः मह्यं नाणकं दत्त्वा गच्छतु इति उक्तवान्। तदा सोमः ऋणम् इति चिन्तयतु, अहं कुत्रापि न गच्छामि, मम ग्रामः अत्रैव अस्ति। अहम् आगमनसमये धनं न आनीतवान् आसम् इति उक्तवान्। अन्यथा गतिर्नास्ति इति चिन्तयन् रामः एकं नाणकं दास्यामि एव इति सोमद्वारा सशपथं वाचयित्वा स्वग्रामं गतवान्। ग्रामं प्राप्य उभौ अपि अवगतवन्तौ यत् आवाम् उभौ अपि परस्परं वञ्चितौ जातौ इति। सोमात् नाणकं वा स्वीकृत्य आगच्छामि इति चिन्तयन् रामः सोमस्य ग्रामं गतवान्। सोमः तस्य ग्रामस्य धनिकस्य गृहे दास्यं कुर्वन् आसीत्। सः रामं दृष्ट्वा माम् एव वञ्चितवान् खलु भवान् इति रोषेण उक्तवान्। भवान् अपि मां वञ्चितवान् एव इति उक्तवान् रामः। तर्हि कृतस्य प्रतीकारः कृतः अभवत् इति सोमः उक्तवान्। तत्सर्वं भवतु नाम नाणकात्मकं ऋणं भवता प्रत्यर्पणीयं खलु अस्ति, तत् इदानीं प्रत्यर्पयतु तावत् इति उक्तवान् रामः। मम समीपे किञ्चित् अपि धनं नास्ति, अतः धनं दातुं तु न शक्नोमि, परन्तु आवयोः कृते लाभः यथा भवेत् तथा एकम् उपायं वदामि, शृणोतु। एतस्य गृहस्य पृष्ठभागे एकः कूपः अस्ति। एकवारं मम स्वामी कूपे निःश्रेणीं स्थापयित्वा अवतरन् दृष्टः आसीत् मया। कूपे धनादिकं किमपि स्यात् कदाचित्। भवान् साहाय्यं करोति चेत् कूपे किम् अस्ति इति ज्ञात्वा ततः तत् स्वीकृत्य आवां द्वौ अपि विभज्य स्वीकरवाव। साहाय्यं करोति वा भवान् इति पृष्टवान् सोमः। रामः क्षणकालं यावत् चिन्तयित्वा सोमस्य प्रस्तावम् अङ्गीकृतवान्। तस्मिन् दिने एव रात्रौ सोमः एकं गोणीस्यूतं रज्जुं च आनीतवान्। ततः उभौ अपि वाटिकां प्रविष्टवन्तौ। रामः रज्जुं गृहीतवान्। सोमः स्यूतेन सह कूपं प्रविष्टवान्। कूपे
बहुधा अन्वेषणं कृतं चेत् अपि किमपि न लब्धम्। एषः रामः महान् वञ्चकः अस्ति। किमपि नास्ति इति वदामि चेत् रज्जुं त्यक्त्वा गच्छेत्। अतः युक्त्या एव उपरि गन्तव्यम् इति चिन्तयित्वा सोमः स्यूते स्वयम् उपविश्य स्यूतं रज्जौ योजयित्वा अत्र विद्यमानं सर्वं स्यूते स्थापयित्वा बद्धवान् अस्मि। स्यूतम् उपरि स्वीकरोतु, पुनः रज्जुम् अधः प्रेषयतु, अहम् उपरि आगच्छामि इति उच्चैः उक्तवान्। रामः उत्साहेन स्यूतम् उपरि स्वीकृतवान्। एषः सोमः विश्वासार्हः न। किमर्थम् एतस्मै भागः दातव्यः? सः कूपे एव भवतु इति चिन्तयित्वा स्यूतं स्वीकृत्य स्वग्रामं प्रति प्रस्थितवान् रामः। तस्मिन् स्यूते सोमः अस्ति इति सः न जानाति स्म। किञ्चित् दूरं यदा गतं तदा स्यूतस्य भारः वोढुम् अशक्यः जातः। अतः रामः स्यूतम् अधः स्थापितवान्। तत्क्षणे एव सोमः स्यूतात् बहिः आगतवान्। हे वञ्चक, मां पुनः वञ्चितवान् वा इति उक्तवान् रामः। भवता किं वा कृतम्? ऋते वञ्चनातः सर्वं स्वायत्तीकरणीयम् इति चिन्तयन् आसीत् खलु भवान्? अतः मया एवं कृतम् इति उक्तवान् सोमः। किं प्रवृत्तस्य विषये चर्चया? भवता नाणकमितं ऋणं प्रत्यर्पणीयम् अस्ति। प्रत्यर्पणं सशपथम् अङ्गीकृतम् अस्ति अपि इति उक्तवान् सोमः। न प्रत्यर्पयामि इति अहं न उक्तवान् खलु। यदा मम समीपे धनं भविष्यति तदा भवता आगत्य स्वीकरणीयम् इति उक्त्वा ततः निर्गतवान् सोमः। गच्छता कालेन सोमस्य विवाहः अभवत्। पत्नी किञ्चित् धनम् अपि आनीतवती। सोमः दास्यात् विमुक्तः सन् किञ्चित् भूमिं क्रीत्वा कृषिम् आरब्धवान्। तस्मात् लाभः अपि अभवत्। तेन धनेन एकं गृहम् अपि निर्मितवान् सः। रामः यथा पूर्वं कष्टेन कार्यं कुर्वन् जीवनं यापयन् आसीत्। अथ कदाचित् रामः सोमेन दातव्यं ऋणं स्मृतवान्। तस्मात् इदानीं वा ऋणं परिस्वीकरणीयम् इति निर्णीय रामः सोमस्य ग्रामं गतवान्। सोमः दूरात् एव रामस्य आगमनं दृष्ट्वा गृहस्य अन्तः गत्वा पत्नीम् उद्दिश्य, भद्रे, रामः ऋणं प्रतिस्वीकर्तुम् आगच्छन् अस्ति। अहं मृतवान् इव अभिनयन् शयनं करोमि। भवती रोदनं कुर्वती उपविशतु इति सूचितवान्। सोमस्य पत्नी तथैव कृतवती। रामः आगत्य सर्वं दृष्टवान्। इतः परं सोमः भवतः ऋणं कथं प्रत्यर्पयेत्? सोमस्य इहलोकव्यवहारः एव समाप्तः अभवत् इति वदन्ती सोमस्य पत्नी रोदनम् अनुवर्तितवती। भगिनी, अलं दुःखेन सोमस्य उत्तरक्रियादिकं समाप्य एव अहं गृहं गमिष्यामि। मित्रस्य निमित्तम् एतावत् वा करणीयं खलु मया इति उक्तवान् रामः। रामः गृहस्य पुरतः स्थित्वा मार्गे गमनागमनं कुर्वन्तां जनानां द्वारा शववाहकानां कृते वार्तां प्रेषितवान्। शववाहकाः अपि आगतवन्तः। बन्धूनाम् आगमनपर्यन्तं शवः नेतुं न शक्यः इति उक्तवती सोमस्य पत्नी। सूर्यास्तः अभवत्। रामः न प्रतिगतवान्। प्रतिवेशिनः आगत्य शवं गृहे स्थापयित्वा भोजनं कर्तुं न शक्यते, अतः शवं ग्रामसमीपस्थे पुराणदेवालये स्थापयन्तु इति सूचितवन्तः। प्रातःकालपर्यन्तं मया एकया एव जीर्णदेवालये स्थातुं न शक्यते इति उक्तवती सोमस्य पत्नी। भवत्याः चिन्ता एव मास्तु, अहम् अस्मि। मम मित्रस्य शवम् अहं रक्षिष्यामि इति उक्तवान् रामः। सोमस्य पत्नी अन्तः गत्वा रहस्येन इदानीं किं करणीयम् इति सोमं पृष्टवती मन्दस्वरेण।
सः मां नयतु नाम भयं किमपि नास्ति इति सोमः उक्तवान्। सोमं शववाहकाः देवालयं प्रापय्य गतवन्तः। रामः शवस्य रक्षणार्थं स्थितवान्। मध्यरात्रे देवालयात् बहिः कोलाहलः श्रुतः। रामः शीघ्रम् अन्तः गत्वा निलीय स्थितवान्। किञ्चित् समयानन्तरं चत्वारः चोराः अन्तः प्रविष्टवन्तः। आनीतानि सुवर्णादीनि चतुर्धा विभक्तानि तैः। तैः एकः खड्गः अपि आनीतः आसीत्। एतं खड्गं कः स्वीकरोति इति चोराणां स्वामी पृष्टवान्। अन्ये चोराः एतेन कार्यं कर्तुं न शक्यते इति उक्तवन्तः। नैव, एषः खड्गः उत्तमः एव अस्ति। पश्यन्तु, एतं शवम् एकेन एव प्रहारेण द्विधा खण्डीकृत्य एतस्य तीक्ष्णतां प्रमाणीकरिष्यामि इति वदन् खड्गं गृहीत्वा सोमस्य समीपं गतवान् चोरनायकः। तत्क्षणे एव सोमः उत्थाय, भोः वराकाः, भवन्तः किमर्थम् अत्र आगतवन्तः इति उच्चैः आक्रोशं कृतवान्। एतत् श्रुत्वा सर्वे चोराः भयेन धावितवन्तः। सोमस्य रहस्यं ज्ञात्वा रामः अन्तर्भागतः बहिः आगतवान्। दृष्टं खलु सर्वम् अपि, अस्माकं कार्यसिद्धिः अभवत्। उभौ अपि एतत् धनं विभज्य स्वीकरवाव इति उक्तवान् सोमः। ततः तौ चोरैः आनीतं सर्वं विभज्य स्वीकृतवन्तौ। अन्यत् सर्वं सम्यक् प्रवृत्तं, परन्तु भवता एकनाणकात्मकं ऋणं प्रतिदातव्यम् अस्ति खलु इति उक्तवान् रामः। ततः द्वयोर्मध्ये कलहः आरब्धः। तावती काले चोराः धावन्तः किञ्चित् दूरं गत्वा स्थितवन्तः आसन्। तत्र चोराणां स्वामी, अद्य वयं सर्वे मूर्खाः अभवाम। वयं भयेन तावत् ऐश्वर्यं त्यक्त्वा आगतवन्तः। कोऽपि देवालयं गत्वा दृष्ट्वा आगच्छति चेत् वरम् इति उक्तवान्। अन्ये त्रयः अपि देवालयं प्रति गमनं निराकृतवन्तः। अन्ततो गत्वा चोरस्वामी एव तत्र गतवान्। देवालयस्य समीपम् आगत्य दूरात् एव सः सर्वम् अवलोकितवान्। अन्तः रामः सोमः च कलहं कुर्वन्तौ आस्ताम्। मया नाणकं न प्राप्तम् इति रामः वदन् आसीत्। भवता एतावता तत् प्राप्तम् एव खलु इति सोमः वदन् आसीत्। तयोः वचनानि श्रुत्वा चोराणां स्वामिनः शरीरं भयेन कम्पमानं जातम्। सः अन्येषां समीपं गत्वा, अहो, तस्मिन् देवालये कति पिशाचाः सन्ति इति न ज्ञायते। एकैकेन अपि एकैकं नाणकं स्वीकृतम् अस्ति इति मन्ये। कैश्चित् एकं नाणकम् अपि न प्राप्तम् इति भाति। अद्य अस्माकं ग्रहगतिः सम्यक् नास्ति। गच्छाम तावत् इति उक्तवान्। सर्वे ततः पलायितवन्तः। कलहायमानौ रामः सोमः च एकं सन्धिम् अङ्गीकृतवन्तौ। तदनुगुणं रामः खड्गं स्वीकृतवान्। सोमेन ऋणं प्रत्यर्पणीयं नास्ति इति निर्णीतम्। रामः गृहम् आगत्य धनेन भूमिं क्रीतवान्। एकां सुन्दरीं तरुणीं परिणीय सुखेन जीवितवान् च। कथा समाप्ता।